अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक्तेषि निषूदन। श्रीभगवानुवाच ताम्यानं कर्मणाम्यासं संन्यासन्तवयो विदुः सर्वकर्मफलत्यागः प्राहुस्त्यागं विचक्षण त्याजं दोषवदित्येते कर्म प्राहुर्मनीषिणः यज्ञदानतपःकर्म न त्याजं निति चापरे निश्चितं मतमुत्तमम् निश्चिनु तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषो व्याघ्र त्रिविध सम्प्रकीर्तितः एत्यान्यपि यज्ञदानतपःकर्म त्याज्यं कार्यमेव तत् यज्ञदानतपःकर्म तपश्चैव त्याज्यं पावनानि मनीषिणः एतानपि तु कर्माणि सन्धं त्यक्त्वा फलानि च कर्तव्यानि तेने पार्थ निश्चितं मतमुत्तमम् नियतस्य तु संन्यासः कर्मणो नोत्पद्यते मोहातस्य परित्यागः तामसः परिकीर्तितः दुःखमेव